ओम् नमः सर्वेभ्यः। अद्य व्याकरणशास्त्रप्रवेशकक्षायाः 43तमं दिनम्। एकवारं गतकक्षायाः स्मरणं कृत्वा अग्रे गच्छामः। तत्र झरोझरि सवर्णे झयो होन्यतरस्यां षष्ठ्योटि पुनः तत्र चत्वम् अमि इति वाच्यम् इत्यपि वार्तिकं ततः परं मूलपाठं च वयं दृष्टवन्तः। तत्र झरोझरि सवर्णे इत्यत्र यत्र हल् वर्णात् परं झर्वर्णः ततः परं तत्सवर्णः झर्वर्णः भवति, तत्र मध्ये झर्वर्णस्य स्थाने मध्ये झर्वर्णस्य लोपः भवति इति वयं दृष्टवन्तः। अत्र व्यञ्जनत्रयम् इति स्मर्तव्यं। तत्र प्रथमं व्यञ्जनं हल्, ततः परं सवर्णौ झर् व्यञ्जनौ इति स्मर्तव्यं। तत्र यदि तथा भवति तदानीं द्वितीयव्यञ्जनस्य लोपः भवति इति सरलार्थः। तत्र उदाहरणमपि दृष्टवन्तः। उद् स्था इत्यत्र पूर्वसवर्णे कृते तकारस्य स्थाने तकारः, इदानीं तत्र अल्पप्राणतकारः, ततः परं महाप्राणौ द्वौ तकारौ, तत्र द्वितीयस्य तकारस्य तन्नाम तकारात् परं विद्यमानस्य तकारस्य लोपः भवति, अतः उत्था इति रूपं भवति। एतद् विकल्पेन भवति, अतः रूपद्वयं भवति। तकारद्वये घटितरूपमेकम्, एकत्र लोपे कृते एकं रूपं। पुनः तत्र उद् स्तम्भ इत्यत्रापि सकारस्य थकारे कृते पुनः तत्र महाप्राणथकारघटितरूपमेकम्, अन्यदेकं रूपं लोपे कृते अन्यदेकं रूपं भवति। एवम् उदाहरणानि दृष्टवन्तः। ततः परं सूत्रद्वयं झयो होन्यतरस्यां तथा षष्ठ्योटि। अत्रापि झयो होन्यतरस्याम् इत्यत्र हकारस्य स्थाने पूर्वसवर्णादेशः भवति इति वयं दृष्टवन्तः। तत्र झै वर्णात् परं विद्यमानस्य हकारस्य स्थाने पूर्वसवर्णः, तत्र झै वर्णादेशः वर्णात् परम् इति चेत् तत्र वर्गतृतीयस्य एव प्रसङ्गः भवति। यदि वर्गतृतीयः वर्णः कोऽपि हकारात् पूर्वं संहितायां भवति तदानीं तत्तुल्यः हकारतुल्यः पूर्वसवर्णः तत्र भवति, तन्नाम वर्गचतुर्थाः आदेशाः भवन्ति इति ज्ञातम्। तत्र उदाहरणं वाक् हरि इत्यत्र वाग्घरि इति गकारः हकारस्य स्थाने भवति, तदानीं रूपद्वयम् अत्र एतत् कार्यमपि विकल्पेन भवति, अतः वाग्हरिः वाग्घरिः एवं रूपद्वयं भवति। पुनः अत्र अच् हलौ इत्यत्रापि अच् हलौ अच् झलौ एवं रूपद्वयं। पुनः मधुलिट् हसति इत्यत्रापि मधुलिट् ढसति मधुलिट् ढसति एवं रूपद्वयं। पुनः तद् हितं तद्धितं, तथा त्रिष्टुभि त्रिष्टुभ्भि एवं रूपद्वयम्। अग्रिमं सूत्रं षष्ठ्योटि इत्यत्रापि यत्र षकारः श्रूयते झै वर्णात् परं, तत्र पुनः षकारात् परं यदि अट् वर्णः भवति तत्र षकारस्य स्थाने चकारादेशः भवति इति दृष्टं। तत्र एकं वार्तिकमपि अस्ति, तदग्रिम् अत्र उदाहरणम् एतावत्पर्यन्तं सूत्रस्य उदाहरणं तु तद् शिवः इत्यत्र षकारात् परं अट् वर्णः इकारः अस्ति, तस्मात् पूर्वं दकारः अपि अस्ति, अतः तत्र विकल्पेन षकारस्य चकारादेशः भवति, अतः तत् शिवः एवं रूपद्वयं। पुनः वाक्शुद्धिः वाक्शुद्धिः एवं रूपद्वयं, तथा वयं दृष्टवन्तः। अग्रे तत्र पुनः एकं वार्तिकमपि वयं दृष्टवन्तः। छत्वममि इति वाच्यम् इत्यत्र अत्र अट् इति एव सूत्रे उक्तमस्ति, परन्तु अम् इत्यावत् पर्यन्तं तस्य व्याप्तिः भवेत् इति आशयेन तत्र वार्तिककारेण छत्वममि इति वाच्यम् इति वार्तिकं निर्मितम्।
तत्र किम् इति उच्यते झै वर्णात् परं शकारात् परं शकारः तथा शकारात् परं पुनः अट् वर्णः इत्येव सूत्रे उक्तं परन्तु वार्तिककारेण अम् इत्यावत् पर्यन्तं भवेत् इति उच्यते यदि तथा भवति तदानीं चकारादेशः भवति अत्र अम् इत्यावत् पर्यन्तं चेत् तत्र हयवरट् पर्यन्तं सूत्रे अस्ति ततः परं लन् ञमङ्गगणनं तत्सर्वम् अत्र युज्यते अतः तत्र श्लोकः इति उदाहरणं शकारात् परं लकारः लन् इत्यत्र गृह्यते अतः तत् श्लोकः इत्यत्र तत् श्लोकः अथवा तत् श्लोकः एवं रूपद्वयं पुनः सुहृत् श्मश्रुः अथवा सुहृत् श्मश्रुः एवं रूपद्वयं तद्वयं दृष्टवन्तः अनेन एतावता तत्र गतपाठः समाप्तः इदानीम् अग्रिमं प्रकरणम् अग्रिमं लघुप्रकरणं स्वीकुर्मः तत्र 4 सूत्राणि वयं युगपत् पठामः अत्र इमानि सर्वाणि अपि अनुस्वारसम्बन्धसूत्राणि एव अतः 4 सूत्राणि नाम मोनुस्वारः नश्चापदान्तस्य झलि अनुस्वारस्य यै परसवर्णः वा पदान्तस्य अत्र स्थूलतया वक्तव्यं चेत् अत्र सूत्रद्वयम् अन्ते अत्र परसवर्णादेशप्रकरणे अस्ति तथा अपरं सूत्रद्वयम् अनुस्वारप्रकरणे अस्ति अत्र प्रक्रिया कथं भवति इति एकवारं वयं ज्ञास्यामः ततः परं सूत्रपठनं कर्तुं प्रयत्नं कुर्मः अहं गच्छामि इत्यत्र अहं गच्छामि इति वाक्यं स्वीकुर्मः यदि तत्र संहिता भवति इति स्वीकुर्मः तत्र अहं गच्छामि तत्र मकारः प्रथमं भवति ततः परं मकारस्य अनुस्वारः अहं गच्छामि इति भवति डाट् अहं वित् डाट् दट्स् वन् ट्रान्स्फर्मेशन् तत्र प्रथमं सोपानं मकारस्य अनुस्वारः इति प्रथमं सोपानं द्वितीयं सोपानं किम् अस्ति अहं गच्छामि तत्र नकारः पञ्चमवर्णः अत्र कवर्गस्य पञ्चमः वर्णः नकारः यः अस्ति सः नकारः अनुस्वारस्य स्थाने भवति प्रथमं मकारस्य अनुस्वारः द्वितीयं सोपानम् अनुस्वारस्य अनुनासिकवर्णादेशः अवगम्यते इति मन्ये इदानीम् अहं करोमि इत्यत्र मकारः भवति तथा परं प्रथमं सोपानं मकारस्य अनुस्वारः भवति डाट् अहं करोमि इति भवति पुनः अनुस्वारस्य अनुनासिकादेशः भवति अहं करोमि तथा नकारादेशः भवति अत्र किं ज्ञातव्यं चेत् तत्र सोपानद्वयं भवति अनुस्वारसन्धौ सोपानद्वयं सामान्यतया दृश्यते इति वयं चिन्तयामः तत्र प्रथमं सोपानं मकारस्य अनुस्वारः द्वितीयं सोपानम् अनुस्वारस्य अनुनासिकवर्णादेशः एवं सोपानद्वयं भवति अत्र प्रथमं सोपानम् अत्र एताभ्यां सूत्राभ्यां भवति मोनुस्वरः नश्चापदान्तस्य झलि इत्यनेन सूत्रद्वयेन मकारस्य अनुस्वारः भवति द्वितीयं सोपानं यदस्ति अनुस्वारस्य अनुनासिकादेशः तत्तु अनेन सूत्रद्वयेन भवति अनुस्वारस्य यै परसवर्णः वा पदान्तस्य अतः युगपत् एतानि 4 सूत्राणि पठनीयानि प्रथमं द्वितीयं अत्र सर्वस्मिन्नपि शास्त्रे इमे द्वे एव सूत्रे अनुस्वारविधायके सूत्रे स्तः in the entire shastra normally these are the only 2 sutrams which can give anuswara astu so monuswarah nascha padantasya jhali यदि अनुस्वारः भवति तस्य पुनः अनुनासिक आदेशः अनुस्वारस्य परसवर्णः वा पदान्तस्य एताभ्यां सूत्राभ्याम् अनुनासिकादेशः भवेत् एवं सोपानद्वयं 4 सूत्राणि इदानीं ततः परं कानिचन सूत्राणि सन्ति मोराजि समक्वौ हेमपरे वा नपरे नः इमानि
त्रीणि अपि सूत्राणि अनुस्वारसम्बन्धसूत्राणि एव, परन्तु तत्र भिन्नं कार्यं भवति। यदि शक्यते अद्य वयं तानि अपि वयं एकवारं पठितुं प्रयत्नं कुर्मः। ततः परं ङोः कुक्तुक्षरि तानि सूत्राणि ततः आरभ्य अन्यानि सूत्राणि वयम् अग्रिमकक्षायां पश्यामः। अस्तु, इदानीम् अग्रे गच्छामः। प्रथमं वयम् अनुस्वारविधायकं सूत्रं पश्यामः, ततः परम् अनुनासिकविधायकं सूत्रं पश्यामः। तत्र प्रथमं सूत्रं मूनुस्वारः। तत्र पदद्वयं मः अनुस्वारः। अत्र मः इति षष्ठी एकवचनान्तं रूपम्, अनुस्वारः इति प्रथमा एकवचनान्तं रूपम्। अत्र हलि सर्वेषाम् इति अनुवर्तते, ततः हलि इति पदम् अनुवर्तते। अत्र पूर्वत्रासिद्धम् अधिकारः प्रचलति, पुनः पदस्य इत्यपि अस्ति, संहितायामपि अस्ति। अत्र एकवारं मः इत्यनेन षष्ठी एकवचनान्तं रूपम्, अतः मकारस्य स्थाने इति अर्थः गम्यते। ततः परम् अनुस्वारः आदेशः, पुनः हलि इत्यनेन हल् वर्णे परे अवगम्यते इति मन्ये। यत्र मकारः तस्मात् परं हल् वर्णः यत्र दृश्यते तत्र मकारस्य स्थाने अनुस्वारादेशः भवति इति अर्थः। अतः मकारः हल् वर्णः, तथा भवति चेत् मकारस्य स्थाने अनुस्वारः। इदानीम् अत्र सरलं सूत्रम्, अत्र विशेषः कोऽपि नास्ति। उदाहरणमेकं पश्यामः। अत्र गृहं गच्छामि इत्यत्र मध्ये संहिता अस्ति, अतः संहितायाम् अधिकारे सूत्रं तत्र प्रवर्तते। अतः मकारस्य मकारात् परं हल् वर्णः गकारः अस्ति, अतः मकारस्य स्थाने अनुस्वारः आदेशः भवति। अतः गृहं गच्छामि इति रूपम् अवगम्यते इति मन्ये। तथा अन्यत्र बालं पश्य इत्यत्रापि संहितायां मकारात् परं यदि हल् वर्णः भवति तदानीं मकारस्य स्थाने अनुनासिकादेशः, क्षम्यताम्, अनुस्वारादेशः। अतः बालं पश्यामि इति रूपं। पुनः हरिं वन्दे, तथा त्रीणि उदाहरणानि वयं द्रष्टुं शक्नुमः। अत्रापि प्लस् इति लेखनीयमासीत्, मया त्यक्तं। सो I have to write, I should have written plus in the middle, so please consider that. अस्तु, अत्र विशेषः कः इति चेत् एतावत् पर्यन्तम् अस्माभिः किं पठितं, यत्र यत्र वाक्येषु अग्रिमपदस्य आरम्भे हल् वर्णः व्यञ्जनं भवति तदानीम् अन्तिमवर्णः यदि मकारः भवति मकारस्य स्थाने अनुस्वारः भवति इति वयं दृष्टवन्तः। यथा अहं गच्छामि इत्यत्र अहं मकारः न भवति, अनुस्वारः एव भवति इति अस्माभिः पठितं। तथा सर्वत्र गृहं गच्छामि इत्यत्रापि मकारः न भवति, अनुस्वारः एव भवति इति वयं दृष्टवन्तः। परन्तु अत्र दिस् वन् थिङ्ग् दट् वी राङ्ग्लि स्टडीड्। सो अत्र किम् इति उच्यते, अत्र संहितायाम् इति स्पष्टम् उच्यते। तन्नाम यत्र संहितायां हल् वर्णः भवति तत्रैव मकारस्य अनुस्वारादेशः भवेत्, अन्यत्र मकारः तथैव तिष्ठति इति अर्थः। तन्नाम यदि लेखनावसरे यदि मध्ये अवधानं व्यवधानं विना लिख्यते तदानीम् अनुस्वार चिह्नं लेखितुं शक्यते, अथवा नो चेत् यदि मध्ये संहिता न भवति तदानीं तत्र मकारः एव भवति अनेन सूत्रेण। अतः अनेन सूत्रेण तत्र अनुस्वारः न भवति, मकारः एव भवति। अवगम्यते इति मन्ये। So till now, everywhere, whether we have a space after makara or no space, if there is a word starting with a vyanjanam consonant, we always replace makara with anuswara. That is actually not correct as per this sutra. So if there is a samhita, if they are very closely placed, then the makara can be replaced as anuswara. And that means even when you are uttering or telling such sentences, it should be told with very less time. Example, संहिता नाम अर्धमात्रायाः न्यूनः कालः, यत्र भवति तत्रैव संहिता भवति, तदानीमेव मकारस्य अनुस्वारः भवति। यदि अहं गृहं किञ्चित् तत्र कश्चन विरामः ततः परं यदि गच्छामि इति वदामि तत्र मकारः एव भवति, अनुस्वारः न भवति।
अस्तु एतद् सूक्ष्मः विषयः चिन्ता नास्ति अतः एतानि उदाहरणे एतेषु यदि संहिता न भवति तत्र मकारः एव भवति अतः गृहं स्पेस् गच्छामि बालं स्पेस् पश्य पश्य हरिं स्पेस् वन्दे एतादृशमेव प्रयोगः दृश्यते अस्तु धन्यवादः वयं पुनः मिलिष्यामः